मुदाकरात्मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्झरं न तादिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तिलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं वरेभवक्तमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयातिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनम् हृदयन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतां तोषतां सुसाहितीं पुत्रतां समाहितायुरष्टभूतिमभ्युपेति सोचिरात् गजाननाय पूर्णाय सांख्य रूप में आए ते विदेहेन च सर्वत्र संस्थिताय नमो नमः अम्याय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनंत विभवायैव परेशां पररूपिणे शिवपुत्राय देवाय गुहागर्जाय ते नमः पार्वती नंदनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुवादीनां विशेषेण कुलदेवाय ते नमः योगकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिके बेयश मोहदाय नमो नमः लंबोदराय वेतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजम् यत्तेन चिन्नेन विघ्नप योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्काश्च किं स्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपः शुक्राद्यश्च शेषाद्यः स्तोतुं शक्ता भवन्ति नः तथापि संस्तोषि त्वं सफूर्त्या त्वद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम् ओम सम्रामि देवदेवेश
वक्रतुण्डं महाबलं षड्क्षरं कृपासिन्धु नमामि ऋन्मुक्तये महागणपतिं देवं महासत्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋन्मुक्तये एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋन्मुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋन्मुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋन्मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋन्मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋन्मुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋन्मुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋन्मुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋन्मुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋन्मुक्तये ये पठेत् ऋन्हरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋन्छेदो भविष्यति निशुम्भ शुम्भ मर्दिनीं प्रचण्ड मुण्ड खण्डिनीं वने रणे प्रकाशिनीं भजामि विन्ध्यवासिनीं त्रिशूल रत्नधारिणीं धराविघातहारिणीं ग्रहे ग्रहे निवासिनीं भजामि विन्ध्यवासिनीं दरिद्र दुःखहारिणीं सतां विभूतिकारिणीं वियोग शोकहारिणीं भजामि विन्ध्यवासिनीं लसत्सुलोललोचनां लतां सदा वरप्रदां कपालशूलधारिणीं भजामि विन्ध्यवासिनीं करे मुदा गदाधरां शिवां शिवप्रदायिनीं वरावराननां शुभां भजामि विन्ध्यवासिनीं ऋषीन्द्रजामिना प्रदातिर्दास्यरूपधारिणीं जले स्थले निवासिनीं भजामि विन्ध्यवासिनीं विशिष्टसृष्टिकारिणीं विशालरूपधारिणीं महोदरां विशालिनीं भजामि विन्ध्यवासिनीं पुरन्दरादिसेवितां मुरादिवंशखण्डिनीं विशुद्धबुद्धिकारिणीं भजामि विन्ध्यवासिनीं ॐ जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वदा नमोस्तुते जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते मधुकैटविद्रावि विधात्री वर्धे नमः रूपं देहि जयं देहि जशो देहि द्विषो जहि महिषासुरनिर्नाशी भक्तान् सुखदे नमः रूपं देहि जयं देहि जशो देहि द्विषो जहि रक्तबीजवदे देवी चण्डमुण्ड विनाशिनी रूपं देहि जयं देहि जशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूर्माक्षस्य च मर्दिनी रूपं देहि जयं देहि जशो देहि द्विषो जहि
वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। अचिन्त्य रूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि जशो देहि द्विषो जहि। स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। चण्डिके सततं ये त्वां मर्च्यन्ति हि भक्तितः। रूपं देहि जयं देहि जशो देहि द्विषो जहि। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं। रूपं देहि जयं देहि जशो देहि द्विषो जहि। विदेहि द्विष्टां नाशं विदेहि बलमुच्चकेः। रूपं देहि जयं देहि जशो देहि द्विषो जहि। विदेहि देवी कल्याणं विदेहि परमां श्रियं। रूपं देहि जयं देहि जशो देहि द्विषो जहि। सुरासुरशिरोरत्न निघ्रिश्चरणे अम्बिके। रूपं देहि जयं देहि जशो देहि द्विषो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि जशो देहि द्विषो जहि। प्रचण्ड दैत्य दर्पगणे चण्डिके प्रणताय मे। रूपं देहि जयं देहि जशो देहि द्विषो जहि। चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। कृष्णेन संस्तुते देवी शश्वतभक्त्या सदाम्बिके। रूपं देहि जयं देहि जशो देहि द्विषो जहि। हिमाचल सुतानाथ संस्तुते परमेश्वरी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। इंद्राणीपति सद भावपूजिते परमेश्वरी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। देवी प्रचण्ड दोर्दण्ड दैत्य दर्प विनाशिनी। रूपं देहि जयं देहि जशो देहि द्विषो जहि। देवी भक्तजनो धाम तथानन्दोदयम्बिके। रूपं देहि जयं देहि जशो देहि द्विषो जहि। पत्नीं मनोरमा देवी मनोवृतानुसारिणीं तारिणीं दुर्ग संसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वां तु महास्तोत्रं पठे नरः स तु सप्तशती संख्या वरमाप्नोति संपदाम्।